नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। मायाकल्पितमातृकामुखमृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। प्रत्यक्षस्य शब्दबाध्यत्वम् इति अद्यतनः विचारः। प्रत्यक्षस्य आगमबाध्यत्वम् इति अस्य केषुचित् पुस्तकेषु निर्देशः अस्ति। ह्यः अस्माभिः प्रत्यक्षस्य अनुमानबाध्यत्वम् इति विचारः दृष्टः। तदनुसारेणैव अयमपि विचारः प्रवर्तते। आदौ सिद्धिकाराणां प्रतिज्ञा यत् शब्दबाध्यम् अपि प्रत्यक्षं भवति। तदुपरि न्यायामृतकाराणां प्रश्नः, यदि प्रत्यक्षस्य शब्दबाध्यत्वम् अङ्गीक्रियते तर्हि मीमांसा विरोधः आयाति इति। ह्यः यथा आसीत् प्रत्यक्षस्य अनुमानबाध्यत्वं स्वीक्रियते चेत् व्यवहारविप्लवो भवति। पशुत्वेन शृङ्गवत्वम् अपि अनुमातुं शक्येत, वह्नेः शैत्यमपि अनुमातुं शक्येत, मीमांसा विरोधो भवति इति यथा प्रश्नाः पूर्वस्मिन् प्रकरणे आसन् तद्वदेव अधुनापि प्रश्नाः भवन्ति। प्रत्यक्षस्य शब्दबाध्यत्वं यदि अङ्गीक्रियेत तर्हि मीमांसा शास्त्रविरोधो भवति इत्यादि प्रश्नाः इतः परं सन्ति। एतावदेव पूर्वपीठिकारूपेण वक्तव्यमस्ति। अनन्तरं विषयप्रवेशः अस्माभिः क्रियते। इदम् आदौ एव वदामि, इदं प्रकरणं सर्वांशेन न समाप्यते अद्य। तथापि मुख्यः पूर्वपक्षः तत् समाधानञ्च अद्य अस्माभिः द्रष्टुं शक्यते। योग्ये स्थले पाठस्य स्थगनं कुर्मः। इदानीं पश्यन्तु, प्रतिज्ञा कीदृशी वर्तते। किञ्च परीक्षितप्रमाणभावशब्दबाध्यम् अपि प्रत्यक्षम् इति। ह्यः मया यदुक्तं तत् स्मरन्तु। इदमपि प्रकरणं प्रत्यक्षबाधोद्धारस्य महाप्रकरणस्य अवान्तरप्रकरणमेव। पृथक् गणनं नापेक्षितम्, अवान्तरप्रकरणम्। ह्यः यथा उक्तमासीत् केवलम् अनुमानं प्रत्यक्षबाधकम् इति न वक्तव्यम्, किन्तु सत्तर्कसचिवम् अनुमानं प्रत्यक्षबाधकम्। तद्वत् प्रकृतेऽपि सिद्धिकारैः जागरूकतया पदप्रयोगः क्रियते। शब्दबाध्यं प्रत्यक्षम् इति न, परीक्षितप्रमाणभावशब्दबाध्यम् अपि प्रत्यक्षम् इति उच्यते। शब्दस्य एकं विशेषणं दीयते, परीक्षितप्रमाणभावत्वं यस्मिन् शब्दे वर्तते सः शब्दः प्रत्यक्षापेक्षया बलवान्। सः शब्दः इत्युक्ते सः आगमः। परीक्षितः प्रमाणभावः यस्य शब्दस्य, सः शब्दः परीक्षितप्रमाणभावः। प्रमाणभावः नाम प्रामाण्यं। यस्य शब्दस्य प्रामाण्यं परीक्षया निश्चितं वर्तते तादृशः शब्दः अपरीक्षितप्रत्यक्षापेक्षया प्रबलो भवति इति अस्माकं प्रतिज्ञा। परीक्षितप्रमाणभावशब्दबाध्यम् अपि प्रत्यक्षम्। एतदुपरि न्यायामृतकारैः प्रश्नानाम् आवलिः एव प्रदर्शिता। बहवः प्रश्नाः सन्ति, तत्र क्रमेण निरूपयामि।
अयं यः विचारः सः अस्माभिः अर्थसङ्ग्रहादिग्रन्थेषु न दृष्टः अस्ति, किन्तु एतत् तुल्यः विचारः कश्चित् शास्त्रान्तरपरिचयवतां प्रसिद्धः एव अस्ति। अहं क्रमेण निरूपणं करोमि। तत्र एका श्रुतिः वर्तते, तस्माद् धूम एवाग्नेर्दिवा ददृशे नार्चिः इति एकं श्रुतिवाक्यं। तस्माद् धूम एवाग्नेर्दिवा ददृशे नार्चिः। अस्य वाक्यस्य यथाश्रुतार्थः कः भवति इत्युक्ते दिवाकाले धूमः एव दृश्यते, वह्निः न दृश्यते इति अस्याः श्रुतेः यथाश्रुतार्थः। दिवाकाले धूमः एव दृश्यते, वह्निः न दृश्यते। तर्हि इदं श्रुत्या प्रतिपादितं, किन्तु इदं प्रत्यक्षबाधितं वर्तते। प्रत्यक्षेण तु दिवाकाले धूमवत् वह्निरपि दृश्यते एव। कथं श्रुत्या वक्तुं शक्यते दिवाकाले वह्निर्न दृश्यते? तर्हि एतादृशस्थले श्रुतिप्रत्यक्षयोः विरोधः आयाति, शब्दप्रत्यक्षप्रमाणयोः परस्परं विरोधः आयाति। शब्दबाध्यं यदि प्रत्यक्षं स्यात् तर्हि किं कर्तव्यं? दिवा वह्निविषयकं यत् प्रत्यक्षं तदप्रमाणम् इति वक्तव्यम्। श्रुतिस्तु प्रत्यक्षापेक्षया बलीयसी, अतः श्रुत्या उक्तः एव अर्थः प्रामाणिकः, प्रत्यक्षं तु श्रुतिविरुद्धमर्थं बोधयति इति कृत्वा प्रत्यक्षमेव अप्रमाणम् इति वक्तव्यमासीत्। किन्तु भगवता जैमिनिना तत्र किं कृतम्? गुणवादस्तु इत्यादि एकं सूत्रमस्ति। अत्र भगवता जैमिनिना प्रतिपादितं यत् एतादृशस्थले प्रत्यक्षविरोधपरिहाराय लक्षणां स्वीकृत्य गौणीवृत्तिं वा स्वीकृत्य श्रुतेः अर्थवर्णनं कर्तव्यम्। प्रत्यक्ष अविरुद्धः अर्थः श्रुत्या प्रतिपादनीयः। प्रत्यक्ष विरुद्धमर्थं श्रुतिः प्रतिपादयितुं न शक्नोति। तर्हि किं जातम्? श्रुति प्रत्यक्षयोः यत्र विरोधः आगतः तत्र भगवता जैमिनिना किं कृतं? श्रुत्या प्रत्यक्षस्य बाधम् अङ्गीकृत्य श्रुतेः यथाश्रुतार्थः संरक्षितः इति न कृतं। किं तर्हि कृतं? तादृशस्थले प्रत्यक्ष अविरोधाय प्रत्यक्षस्य विरोधः मा भूत् इत्येतदर्थं श्रुतेः लक्षणया गौण्या वा वृत्त्या अर्थः स्वीकृतः। इयं श्रुतिः अर्थवादरूपा। अस्याः श्रुतेः स्वार्थे तात्पर्यं नास्ति, स्वार्थस्तु प्रत्यक्षविरुद्धो वर्तते। अतः गौणः अर्थः श्रुतेः भवतु, स च अर्थः प्रत्यक्ष अविरुद्धः एव। तर्हि अत्र मीमांसकानां कः आशयः? प्रत्यक्ष विरोधो भवति चेत् प्रत्यक्ष विरोधम् अविगणय्य श्रुत्या स्वार्थः बोधनीयः इति न, किन्तु प्रत्यक्ष विरोध परिहारार्थं यत्नो विधेयः। कथं प्रत्यक्ष विरोधः परिहर्तव्यः? श्रुतेः गौणार्थम् उक्त्वा प्रत्यक्ष विरोधः परिहर्तव्यो वर्तते। इदं वेदान्तिना उक्तमिति नास्ति, भगवता जैमिनिना एव तथा उक्तम्। प्रत्यक्ष विरुद्धः अर्थः श्रुत्या न बोधयितुं शक्यते, किन्तु तादृशस्थले श्रुतेः गौणार्थता वाच्या इति। इदमेकं स्थलम्। अपरं स्थलं वर्तते, कश्चित् मन्त्रः वर्तते। अदितिर्द्यौरदितिरन्तरिक्षम् अदितिर्माता स पिता स पुत्रः। अदितिः द्यौर्भवति, अदितिः अन्तरिक्षं भवति, अदितिरेव माता अदितिरेव पिता अदितिरेव सर्वम् इति अदितेः सर्वात्मकत्वम् अनेन मन्त्रेण उक्तम्। किन्तु अदितेः सर्वात्मकत्वं नास्ति इति प्रत्यक्षप्रमाणेन अवगन्तुं शक्यते। तर्हि इदानीं श्रुतिप्रत्यक्षयोर्विरोधः आयाति। किं क्रियतामित्युक्ते पुनरपि भगवान् जैमिनिः गुणादविप्रतिषेधः स्यात् इत्यस्मिन् सूत्रे भगवता जैमिनिना प्रतिपादितं। तत्रापि प्रत्यक्षविरोधपरिहाराय स्थावकत्वं स्वीकर्तव्यं, तस्य मन्त्रस्य स्तुतिपरत्वं स्वीकर्तव्यं। प्रत्यक्षविरुद्धः अर्थः श्रुत्या बोधयितुं न शक्यते इति। इतः परं तृतीयं यत् स्थलमस्ति तदस्माभिः कदाचित् पठितं स्यात्।
यजमानः प्रस्तरः इति एकं वाक्यमस्ति। यजमानः प्रस्तरो भवति इति वाक्यस्य अर्थः। यजमानाभिन्नः प्रस्तरः। प्रस्तरः इत्युक्ते दर्भमुष्टिविशेषः। तर्हि यजमानप्रस्तरयोः अभेदं बोधयति इयं श्रुतिः। किन्तु प्रत्यक्षेण तु प्रस्तरयोः भेदः एव अवगम्यते। तर्हि किं क्रियताम्? श्रुतिः यदि प्रत्यक्षापेक्षया प्रबला स्यात् तर्हि प्रत्यक्षविरोधम् अविगणय्य प्रत्यक्षं बाधित्वा श्रुत्या स्वार्थः प्रतिपादनीयः। किमर्थं तादृशस्थले गौणी वृत्तिं स्वीकृत्य प्रत्यक्षविरोधः मीमांसकैः परिह्रियते? अत्रापि तत्सिद्धिजातिसारूप्य प्रशंसा समवायाः इत्यादि एकं दीर्घं सूत्रं वर्तते। तस्मिन् सूत्रे मीमांसकैः किमुक्तं? यजमानः प्रस्तरः इत्यत्र यजमानप्रस्तरयोः अभेदः न स्वीकर्तव्यः, किन्तु गौण्यावृत्त्या गौणः कश्चिदर्थः स्वीकर्तव्यः। गौणार्थः किमर्थं स्वीकृतः? प्रत्यक्ष अविरोधाय। मुख्यार्थः कुतः न स्वीकृतः? मुख्यार्थे स्वीकृते प्रत्यक्ष प्रमाणेन विरोधो भवति, इदं न उचितम्। प्रत्यक्ष अविरोधाय गौण्या वा लक्षणया वा तादृशस्थले अर्थः स्वीकर्तव्यः। अतः इमानि उदाहरणानि न्यायामृतकारैः किमर्थं प्रदर्श्यन्ते? श्रुतिबाध्यं यदि प्रत्यक्षं स्यात् तर्हि एतादृशस्थलेष्वपि श्रुतिबाध्यत्वं प्रत्यक्षस्य अङ्गीकर्तव्यमासीत्, किन्तु पूर्वमीमांसकैः तथा न कृतं। प्रत्यक्ष अविरोधाय श्रुतेरेव अन्यथा नयनं कृतं। तर्हि किमवगम्यते? प्रत्यक्षश्रुत्योर्विरोधे प्रत्यक्ष अविरुद्धः अर्थः श्रुतेर्भवतु इति खलु पूर्वमीमांसकानाम् आशयः अवगम्यते। किञ्च कदाचित् वेदान्ती वदेत् पूर्वमीमांसकैः तथा स्वीक्रियते, अस्माभिस्तु न स्वीक्रियते इति। यदि वेदान्ती वदेत् तर्हि तं प्रति अन्यदेकम् उदाहरणमस्ति। तत्त्वमसि इत्यत्र तर्हि लक्षणा किमर्थम् आश्रिता? तत्पदस्य सर्वज्ञत्वादि विशिष्टं चैतन्यमित्यर्थः, त्वंपदस्य अल्पज्ञत्वादि चैतन्यमित्यर्थः। द्वयोः अभेदः प्रत्यक्षे विरुद्धः वर्तते। तर्हि तत्रापि सर्वज्ञस्य अल्पज्ञेन सह अभेदः प्रत्यक्ष प्रमाणेन बाधितो वर्तते। अतः तत्रापि प्रत्यक्ष अविरोधाय भवता लक्षणाश्रिता। अतः पूर्वमीमांसकैरेव तथा क्रियते, अस्माभिस्तु शब्दस्यैव प्राबल्यं स्वीक्रियते, शब्दबाध्यत्वं प्रत्यक्षे नास्ति इति नैव स्वीक्रियते इति न वक्तव्यं। त्वयापि अद्वैतिनापि तत्त्वमस्यादिवाक्येषु लक्षणा आश्रिता वर्तते। किमर्थं तत्त्वमस्यादिवाक्ये लक्षणाश्रयणं कृतं? प्रत्यक्ष अविरोधाय। तत्र कः विरोधः इत्युक्ते तत्पदार्थ त्वं पदार्थयोः अभेदः प्रत्यक्षेण बाधितः। न हि सर्वज्ञः अल्पज्ञो भवितुमर्हति। अहम् अल्पज्ञः इत्येव मम प्रतीतिः, अहं सर्वज्ञः न इत्यपि ज्ञायते मया। तर्हि प्रत्यक्ष अविरोधाय खलु तत्त्वं पदयोः लक्षणा स्वीकृता। तर्हि पूर्वमीमांसकैस्तथा उच्यते, मया तथा न उच्यते इति न वक्तव्यं त्वया इति न्यायामृतकाराणाम् आशयो वर्तते। यदि वेदान्तिना यथा उक्तं तथा श्रुतेः बलवत्वं स्वीकृत्य श्रुत्या प्रत्यक्षं बाध्येत तर्हि पूर्वोदाहृतेषु सर्वेषु स्थलेषु श्रुत्या एव प्रत्यक्षस्य बाधः वक्तव्यः आसीत्। प्रत्यक्ष विरोधम् अविगणय्य श्रुतेः स्वार्थपरत्वं स्वीकर्तव्यम् आसीत्। किन्तु पूर्वोत्तरमीमांसकाभ्याम् उभाभ्यामपि प्रत्यक्ष अविरोधाय लक्षणां स्वीकृत्य अर्थवर्णनं कृतं। तर्हि प्रकृतेपि तथा जगन्मिथ्यात्वं श्रुत्या बोध्यते इति उच्यते भवता। प्रत्यक्षेण तु जगतः सत्यत्वम् अङ्गीक्रियते। तर्हि श्रुतेः गौणार्थता भवतु तादृशस्थलेऽपि प्रत्यक्ष विरोध परिहाराय नेह नानास्ति किञ्चन एकमेवाद्वितीयमित्यादि श्रुतीनामपि गौण्या वा लक्षणया वा प्रत्यक्ष अविरुद्धः अर्थः कुतो न प्रतिपाद्यते इति न्यायामृतकाराणां प्रश्नः। एतावत्पर्यन्तं यः भागः तद्बोधकपङ्क्तिं पठामि। किञ्च परीक्षित प्रमाण भाव शब्द बाध्यम अपि प्रत्यक्षम्। इदन्तु प्रतिज्ञावाक्यम्। एतदुपरि शङ्काः। ननु प्रत्यक्षं यदि शब्दबाध्यं स्यात् तदा जैमिनिना तस्माद् धूम एवाग्नेर्दिवा ददृशेन अर्चिः इत्याद्यर्थवादस्य कमा अदितिर्द्यौरदितिरन्तरिक्षम् इत्यादि मन्त्रस्य च दृष्टविरोधेन अप्रामाण्ये प्राप्ते गुणवादस्तु
गुणादविप्रतिषेधः स्यात् इत्यादिना गौणार्थता नोच्येत। भगवता जैमिनिना एतादृशस्थले गौणार्थता नोच्येत। कुतः? प्रत्यक्षापेक्षया श्रुतिः बलवती खलु। तर्हि श्रुत्या एव प्रत्यक्षस्य बाधः कर्तव्यः। श्रुतेः गौणार्थता न उच्येत भगवता जैमिनिना यदि शब्दबाध्यं प्रत्यक्षं स्यात् तर्हि। तत्सिद्धि जाति सारूप्य प्रशंसा भूमलिंग समवायाः इति तत्सिद्धि पेटिकायाम्। इदानीं यजमानः प्रस्तरः इति वाक्यं अधिकृत्य यस्मिन् अधिकरणे विचारः कृतः तदेकम् अधिकरणमिति नास्ति, बहूनि अधिकरणानि सन्ति। तेषाम् अधिकरणानां यः समूहः तस्य पारिभाषिकं पूर्वमीमांसकैः कृतं नाम वर्तते तत्सिद्धिपेटिका इत्युक्ते इति पेटिका इत्युक्ते समूहः, अधिकरणानां समूहः। तर्हि तत्र एकस्मिन् अधिकरणे किं चिन्तितमस्ति? यजमानः प्रस्तरः इत्यादेर्गौणार्थता च न उच्येत भगवता जैमिनिना, किन्तु गौणार्थता उक्ता। तेन किम् अवगम्यते? शब्दबाध्यत्वं प्रत्यक्षस्य नास्ति, किन्तु प्रत्यक्षानुसारेण एव श्रुतेरर्थो वक्तव्यः इति अवगम्यते। अस्तु, त्वयापि प्रत्यक्ष अविरोधाय तत्त्वं पदयोर्लक्षणा न उच्येत। यदि शब्दबाध्यं प्रत्यक्षं स्यात् तर्हि तत्त्वमसि इति वाक्ये लक्षणां विनैव अर्थवर्णनं कर्तव्यं। प्रत्यक्ष विरोध परिहारार्थं किमर्थं लक्षणादिकं स्वीकर्तव्यं? किमर्थं तादृशो यत्नः विधेयः? त्वयापि अद्वैतिना अपि प्रत्यक्ष अविरोधाय तत्त्वं पदयोर्लक्षणा न उच्येत। कुतः न उच्येत? श्रुति विरोधे प्रत्यक्षस्यैव प्रामाण्य असंभवात्। मम पुस्तके मुद्रणदोषः अस्ति। साक्षात् मुद्रण इत्युक्ते साक्षात् विपरीतः अर्थः भवति। श्रुति विरोधे प्रत्यक्षस्यैव प्रामाण्य संभवादिति मुद्रितं, तद् अनुचितं। प्रामाण्य असंभवादिति समीचीनः पाठः। श्रुति विरोधे प्रत्यक्षस्य प्रामाण्यं न संभवति खलु। तर्हि किमर्थम् एतादृशस्थलेषु लक्षणा आश्रिता प्रत्यक्ष अविरोधाय इति प्रश्नकर्तुः आशयो वर्तते। तत्र मध्ये एका अवान्तरशङ्का कर्तुं शक्यते। भोः, यजमानः प्रस्तरः इत्यादि स्थलानि सन्ति सम्यक्, किन्तु मदीयं मतं भवता सम्यक् अवगन्तव्यं। श्रुतिमात्रं प्रत्यक्षापेक्षया प्रबलम् इति अस्माकं नाशयः। सिद्धान्तलेशसङ्ग्रहः यैः दृष्टः स्यात् द्वितीयपरिच्छेदेपि अयं विचारः आगतः अस्ति। श्रुतिमात्रं प्रत्यक्षापेक्षया प्रबलम् इति वेदान्तिनां सिद्धान्तो नास्ति। तात्पर्यवती श्रुतिः प्रत्यक्षादिभ्यः बलवती इत्येव भामतीकारादिभिः स्वीकृतं वर्तते। यजमानः प्रस्तरः इति श्रुतेस्तु स्वार्थे तात्पर्यं नास्ति, अतः सा अपि श्रुतिः भेदग्राहि प्रत्यक्षापेक्षया प्रबला इति वेदान्तिना न स्वीक्रियते। अतः तत्र प्रत्यक्ष अविरुद्धः एव अर्थः कश्चित् वक्तव्यः। तात्पर्यवती श्रुतिरेव प्रत्यक्षादिभ्यः प्रबला, न श्रुतिमात्रम्। यजमानः प्रस्तरः इति श्रुतेस्तु स्वार्थे तात्पर्यं नास्ति, किन्तु सा श्रुतिः अर्थवादः। कस्यचित् केनचित् विधिवाक्येन सह अस्य एकवाक्यतां सम्पाद्य प्रशंसापरत्वं वक्तव्यं, स्वार्थे तात्पर्यं नास्ति। अतः तादृशस्थले प्रत्यक्ष विरोध परिहारार्थं गौणीवृत्तिः आश्रिता इति वक्तुं शक्यते। अद्वैतवाक्यं तु न तथा। अद्वैतवाक्यं तु स्वार्थे तात्पर्यवद्वर्तते। तर्हि तात्पर्यवती श्रुतिस्तु प्रत्यक्षादिभ्यः प्रबला वर्तते। अतः सर्वापि श्रुतिः प्रत्यक्षादिभ्यः प्रबला इति न। भवता यानि स्थलानि उदाहृतानि तत्र श्रुतेः स्वार्थे तात्पर्यं नास्ति, किन्तु अद्वैतवाक्यं तथा न। अद्वैतवाक्यस्य स्वार्थे तात्पर्यम् अस्ति, तच्च तात्पर्यग्राहकैः लिङ्गैः निर्णेतुं शक्यते। अतः अद्वैतवाक्यं तु प्रत्यक्षादिभ्यः बलवद्भवति। अतः अद्वैतवाक्येनैव प्रत्यक्षस्य बाधो भवति। यजमानः प्रस्तरः इति तु तात्पर्यवती श्रुतिः न, अतः तस्याः श्रुतेः अर्थवर्णनं यदा क्रियते तदानीं प्रत्यक्ष अविरुद्धः एव अर्थः गौण्या वा लक्षणया वा वर्णनीयः इति एका अवान्तरशङ्का तत्र कर्तुं शक्यते। किन्तु समाधानं न्यायामृतकारैरुच्यते। केन उक्तं यजमानः प्रस्तरः इत्यत्र स्वार्थे तात्पर्यं नास्ति इति? स्वार्थे तात्पर्यम् अस्ति न वा इति कथं ज्ञातव्यं? तात्पर्यग्राहकलिङ्गानां परिशीलनं कृत्वा इदं ज्ञातुं शक्यते। तत्र यजमानः प्रस्तरः इत्यत्रापि एकं लिङ्गम् अहं प्रदर्शयामि। किमित्युक्ते अपूर्वत्वम् एकं लिङ्गम्। सर्वेषाम् अस्माकं षड्विधानि तात्पर्यलिङ्गानि परिचितानि एव। उपक्रमोपसंहारौ, अभ्यासः, अपूर्वता, फलम्, अर्थवादोपपत्ती च लिङ्गं तात्पर्यनिर्णये इति षड्विधानि लिङ्गानि सन्ति।
तत्र प्रत्येकं लिङ्गम् अपेक्षितम् इति कोऽपि आग्रहो नास्ति। एकं लिङ्गमस्ति चेदपि तात्पर्यं ग्रहीतुं शक्यते। अन्यानि लिङ्गानि अपि सन्ति चेत् महान् सन्तोषः, निश्चयात्मकं ज्ञानं यद्वर्तते तद् इतोपि दृढं भवति इति। किन्तु सर्वाणि लिङ्गानि न सन्ति इति कृत्वा तात्पर्यं न निर्णेतुं शक्यते इति नास्ति। एकं लिङ्गं लभ्यते चेदपि तात्पर्यं निर्धारयितुं शक्यते। इदानीं यजमानः प्रस्तरः इत्यस्याः श्रुतेः स्वार्थः कः, प्रतीयमानः अर्थः कः इत्युक्ते यजमानाभिन्नः प्रस्तरः। अयम् अंशः प्रमाणान्तरेण नैव अवगतः अस्ति। तर्हि प्रमाणान्तरेण अज्ञातं ज्ञापयति चेत् तत्र तात्पर्यमस्ति इति अवगन्तव्यम्। अपूर्वत्वम् इति तात्पर्यलिङ्गम् अत्रापि वर्तते। मानान्तरेण अनधिगतार्थबोधकत्वम् इदमेव खलु अपूर्वत्वम्। तर्हि यजमानः प्रस्तरः इत्यत्र अपूर्वत्वरूपतात्पर्यलिङ्गम् अस्ति इति कृत्वा तस्मिन् वाक्यार्थेऽपि तात्पर्यमस्ति इति स्वीकर्तव्यम्। तर्हि सापि तात्पर्यवती श्रुतिः भविष्यति। तर्हि तात्पर्यवती श्रुतिः प्रत्यक्षादिभ्यः प्रबला इति त्वया यदि उच्येत तर्हि तत्र किमर्थं प्रत्यक्ष अविरोधाय गौणीवृत्तिः आश्रिता इति प्रश्नः अनुवर्तते। अस्तु, एकमेव लिङ्गं वर्तते खलु, सर्वाणि लिङ्गानि न सन्ति इति न वक्तव्यम्। एकं लिङ्गं वर्तते चेत् तावतापि तात्पर्यनिर्णयो भविष्यति। इतराणि लिङ्गानि तादृशस्थले अनुवादकानि भवन्ति। तत्र एकम् उदाहरणं न्यायामृतकारैः प्रदर्श्यते। किम् उदाहरणम् इत्युक्ते आत्मनः भेदं बोधयन्त्यः काश्चन श्रुतयः सन्ति। द्वासुपर्णा इत्यादयः श्रुतयः द्वैतमतरीत्या काभिश्चित् श्रुतिभिः आत्मनः परस्परं भेदो वर्तते, जीवानां परस्परं भेदो वर्तते, जीवेशयोः भेदो वर्तते इति बोधयितुं काश्चन श्रुतयः सन्ति। तत्र वेदान्तिभिः किं क्रियते इत्युक्ते प्रत्यक्षसिद्धो भेदः अनूद्यते इति व्यवहारः क्रियते। प्रत्यक्षसिद्धं भेदम् अनूद्य कश्चित् नूतनः विषयः बोधनीयः। श्रुतेः तत्र भेदबोधने तात्पर्यं नास्ति, किन्तु प्रत्यक्षेण सिद्धः एव बोधः श्रुत्या अनूद्यते इति उच्यते खलु वेदान्तिना। तद्वत् एकेन तात्पर्यग्राहकलिङ्गेन तात्पर्यं निर्णीयते। इतराणि लिङ्गानि किं कुर्वन्ति? ज्ञातस्यैव अर्थस्य अनुवादं कृत्वा दार्ढ्यं सम्पादयन्ति इतराणि लिङ्गानि इति स्वीकर्तुं शक्यते इति वदन्ति। तर्हि अयं प्रश्नः अस्ति अवान्तरशङ्का मध्ये। पङ्क्तिं पठामि। न च तात्पर्यलिङ्गानाम् उपक्रमादीनाम् अत्र सत्वात् न अद्वैतश्रुतीनाम् अमुख्यार्थत्वम् इति वाच्यम्। इत्युक्ते अनया पङ्क्त्या किं कृतमस्ति? अनया पङ्क्त्या किं कृतमस्ति इत्युक्ते पूर्वोदाहृतेषु स्थलेषु याः श्रुतयः उदाहृताः तास्तु तात्पर्यवत्यः न सन्ति, तासां स्वार्थे तात्पर्यं नास्ति, किन्तु अद्वैतवाक्यस्य तु स्वार्थे तात्पर्यमस्ति। अतः अद्वैतवाक्यस्य तु प्रत्यक्ष अविरुद्धः अर्थः वर्णनीयः इति आग्रहः न क्रियताम् इति न च वाच्यम् इति न्यायामृतकाराः वदन्ति। तात्पर्यलिङ्गानाम् उपक्रमादीनाम् अत्र अद्वैतवाक्ये सत्त्वात् अद्वैतवाक्यं तात्पर्यवती श्रुतिः भवति। तात्पर्यवती श्रुतिस्तु प्रत्यक्षादिभ्यः प्रबला भवति। अतः तादृशस्थले गौणार्थः न स्वीकर्तव्यः, तादृशस्थले लक्षणया अर्थवर्णनं न कर्तव्यं खलु इति न च वाच्यमिति न्यायामृतकाराः वदन्ति। कुतः? यजमानः प्रस्तरः इत्यादौ अपूर्वत्वादि एकैकलिङ्गस्य तात्पर्यग्राहकस्य विद्यमानत्वात्। भोः, तथा उच्यते चेत् यजमानः प्रस्तरः इत्यत्रापि तात्पर्यग्राहकं लिङ्गं लभ्यते। अपूर्वत्वम् इति तत्र तात्पर्यग्राहकं लिङ्गं वर्तते। अपूर्वत्वं नाम मानान्तरेण अनधिगतबोधकत्वम्। यजमानप्रस्तरयोः अभेदः मानान्तरेण नैव सिद्धः अस्ति, अनया एव श्रुत्या सह बोध्यते। तर्हि अपूर्वत्वमिति तात्पर्यग्राहकं लिङ्गं तत्र वर्तते इति कृत्वा इयमपि श्रुतिः तात्पर्यवती भवति। तात्पर्यवती श्रुतिः प्रत्यक्षादिभ्यः प्रबला चेत् किमर्थं तत्र गौणः अर्थः स्वीकृतः इति प्रश्नः पुनरायाति। यजमानः प्रस्तरः इत्यादौ अपूर्वत्वादि एकैकलिङ्गस्य तात्पर्यग्राहकस्य विद्यमानत्वात्। तत्र पुनः शङ्काम् उक्त्वा सङ्गतिर्योजनीया। भोः, एकमेव लिङ्गं वर्तते खलु, सर्वाणि लिङ्गानि न सन्ति इति तत्र न वक्तव्यं। कुतः? एकैकलिङ्गस्य तात्पर्यनिर्णायकत्वे लिङ्गान्तरम् अनुवादकम् एव सर्वाणि लिङ्गानि अपेक्षितानि इति केनापि आग्रहः न क्रियते। तात्पर्यग्राहकम् एकं लिङ्गमस्ति चेदपि तात्पर्यं निर्णेतुं शक्यते।
लिङ्गान्तराणि सन्ति चेत् तानि अनुवादं कुर्वन्ति इति स्वीकर्तव्यम्। एकैकलिङ्गस्य तात्पर्यनिर्णायकत्वे लिङ्गान्तरम् अनुवादकम् एव। तत्र एकम् उदाहरणं, त्वन्मते प्रत्यक्षसिद्धे भेदे श्रुतिरिव। द्वैतिनां मते तु श्रुतिः तत्र प्रमाणं, न तु अनुवादः। किन्तु अद्वैतिभिः भेदबोधकश्रुतेः कथमर्थः उच्यते इत्युक्ते भेदस्तु प्रत्यक्षसिद्धो वर्तते। प्रत्यक्षसिद्धे भेदे श्रुतिः पुनः अपि भेदं बोधयति इत्युक्ते अनधिगतम् अंशं तु न बोधयति, किन्तु अधिगतार्थबोधकत्वमेव वर्तते। तर्हि अनुवादकत्वमेव वर्तते। अनुवादस्य प्रयोजनं नास्ति इति न, अनुवादस्यापि प्रयोजनमस्ति। यत् मया प्रमाणान्तरेण गृहीतं तत् पुनः प्रमाणान्तरेण बोध्यते चेत् निश्चयः दृढो भवति खलु। तर्हि अनुवादः निष्प्रयोजनः इति नास्ति, प्रयोजनमस्ति। प्रकृते किं यजमानः प्रस्तरः इत्यत्र अपूर्वत्वरूपतात्पर्यग्राहकलिङ्गेन तस्याः श्रुतेः तात्पर्यवत्वं निश्चेतुं शक्यते। तथापि भवता तत्र प्रत्यक्षविरोधपरिहारार्थं गौणीवृत्तिः आश्रिता वर्तते इति उच्यते। एकैकलिङ्गस्य तात्पर्यनिर्णायकत्वे लिङ्गान्तरम् अनुवादकम् एव। त्वन्मते प्रत्यक्षसिद्धे भेदे श्रुतिरिव। किं बाहुल्येन? बाहुल्येन लिङ्गानां का अपेक्षा इति चेत् न। इदानीं दृष्टान्तवैषम्यं वक्तव्यं। पूर्वपक्षिणा यानि स्थलानि उक्तानि तत्र तत्त्वमसि इति स्थलं विहाय अन्यत् सर्वं सम्यक् एव। इत्युक्ते तत्त्वमसि इत्यत्र तेन यादृशः अर्थः वर्णितः तस्य खण्डनं तु सिद्धिकारैः पश्चात् क्रियते। इतरेषु स्थलेषु पूर्वपक्षिणा यद् आपादनं कृतमस्ति, आपादनं न समीचीनं, किन्तु पूर्वमीमांसकानां प्रक्रिया या उक्ता सा समीचीना एव। तत्र तस्मात् धूम एव अग्निर्दिवा ददृशे इति वा भवतु, अदितिर्द्यौरदितिरन्तरिक्षम् इति श्रुतिर्वा भवतु, यजमानः प्रस्तरः इति वा भवतु, तेषां तु प्रत्यक्ष विरुद्धः अर्थः नैव बोधयितुं शक्यते। तादृशस्थले प्रत्यक्षस्यैव प्राबल्यं भवति, श्रुतेः दौर्बल्यं भवति। अतः यथा श्रुतार्थः स्वीकर्तुं न शक्यते, प्रत्यक्ष अविरुद्धः एव अर्थः बोधनीयः। तर्हि प्रत्यक्षविरोधपरिहारार्थं गौणी वा लक्षणा वा तत्र आश्रयणीया एव। अद्वैतवाक्ये तथा न इति वक्तव्यम्। इत्युक्ते दृष्टान्तदार्ष्टान्तिकयोः वैषम्यं प्रतिपादनीयम् अस्ति। अतः पुनः स्मर्तव्यं किम् उक्तमासीत्? परीक्षितस्य प्राबल्यम्। इदानीं पूर्वपक्षिणा यानि स्थलानि उक्तानि तत्र प्रत्यक्षप्रमाणं परीक्षितं वर्तते, अर्थक्रिया संवादोपेतं वर्तते। सजातीय संवादः विजातीय संवादः विसंवाद अभावरूपा परीक्षा तादृशस्थले प्रत्यक्षस्य क्रियते चेत् प्रत्यक्षस्यैव परीक्षितं प्रामाण्यं भवति, शब्दस्य तु अपरीक्षित प्रामाण्यं नास्ति इति अवगन्तुं शक्यते दृष्टान्तेषु। अद्वैतवाक्ये तथा न। अद्वैतवाक्यस्य विरोधी यत् प्रत्यक्षमस्ति तस्य प्रामाण्यं न परीक्षितं वर्तते। तर्हि अपरीक्षित प्रत्यक्षं तु दुर्बलं भवति। उदाहृतस्थलेषु प्रत्यक्षस्य परीक्षितत्वात् प्राबल्यं वर्तते। वेदान्तवाक्यापेक्षया तु प्रत्यक्षस्य प्राबल्यं कुतो नास्ति? तत्र परीक्षा कर्तुं न शक्यते। कथं परीक्षा कर्तुं न शक्यते इत्युक्ते सत्त्वं प्रत्यक्षेण गृह्यते खलु इति सः वदति। एकवारं घटं पश्यामि, घटः सन्नित्येव ज्ञानं भवति, पुनः घटं पश्यामि, घटः सन्नित्येव ज्ञानं भवति, पुनः पुनः घटं पश्यामि, सन्नित्येव ज्ञानं भवति। तर्हि किं सजातीयसंवादः अस्ति खलु। तत्र गत्वा पश्यामि घटः मया प्राप्यते, तर्हि मम प्रवृत्तिः संवादिनी जाता, तर्हि विसंवादोऽपि नास्ति इति परीक्षा तत्रापि कर्तुं शक्यते खलु इति एकः प्रश्नः स्यात्। किन्तु घटस्सन्नित्यत्व त्रैकालिकनिषेध अप्रतियोगित्वरूपं सत्त्वं ग्रहीतुं न शक्यते। मिथ्यात्वविरोधि सत्त्वं चक्षुरादिप्रमाणेन ग्रहीतुं न शक्यते इति विस्तरेण प्रत्यक्षबाधोद्धारस्य प्रथमे प्रकरणे निरूपितम् अस्ति। सत्त्वानिरुक्तिप्रकरणमिति। प्रत्यक्षयोग्यस्य सत्त्वस्य निर्वचनं कर्तुं न शक्यते। यत् सत्त्वं चक्षुषा गृह्यते तन्मिथ्यात्वविरोधी न, यत्तु मिथ्यात्वविरोधि सत्त्वं तत् प्रत्यक्षेण ग्रहीतुं न शक्यते इति विस्तरेण उक्तमस्ति। अतः प्रकृते किमागतम् इत्युक्ते अद्वैतवाक्यस्य विरोधी यत् सत्त्वग्राहि प्रत्यक्षमित्युच्यते तत् प्रत्यक्षं परीक्षितं नास्ति। तर्हि अपरीक्षितं प्रत्यक्षं दुर्बलं भवति परीक्षितश्रुत्यपेक्षया। श्रुतेः परीक्षा कथं कर्तव्या इत्युक्ते तदर्थं तात्पर्यग्राहकलिङ्गानि सन्ति। तर्हि प्रकृते किमागतम्? उदाहृतस्थलेषु प्रत्यक्षस्य प्राबल्यमस्ति, दार्ष्टान्तिके प्रत्यक्षस्य प्राबल्यं नास्ति। तत्र किं कारणं?
दृष्टान्तेषु प्रत्यक्षस्य परीक्षितं प्रामाण्यं वर्तते, दार्ष्टान्तिके तु प्रत्यक्षम् अपरीक्षितं वर्तते। अपरीक्षितमिति कृत्वा दुर्बलं, तर्हि तादृशस्थले श्रुत्या एव प्रत्यक्षस्य बाधः वक्तव्यः, न तु प्रत्यक्षानुसारेण श्रुतेरेव अन्यथा नयनं कर्तव्यम् इति सिद्धिकाराणाम् आशयः अस्ति। पश्यन्तु, पङ्क्तिं पठामि। वाक्यशेष प्रमाणान्तर संवाद अर्थक्रियादि परीक्षा परीक्षितस्य प्रत्यक्षस्य प्राबल्येन इत्युक्ते दृष्टान्तेषु एतादृशी स्थितिः वर्तते। वाक्यशेषः कुत्रचित्, वाक्यशेषः इत्युक्ते सन्निधौ विधिवाक्यं वर्तते चेत् विधिवाक्येन एकवाक्यताम् आदायैव अर्थवादस्य अर्थवर्णनं कर्तव्यम्। अर्थवादस्य स्वार्थे प्रामाण्यं नास्ति इति मीमांसकैः बहुधा अधिकरणेषु निरूपितं वर्तते। तर्हि वाक्यशेषः इत्युक्ते विधिवाक्यं स्वीकर्तव्यं। तर्हि विधिना एकवाक्यत्वं वक्तव्यं, तर्हि प्रशंसापरत्वमेव वक्तव्यं। वायुर्वै क्षेपिष्ठा देवता इत्यादीनां प्रशंसापरत्वं वक्तव्यं। तस्मात् धूम एवाग्निर्दिवा ददृशे इत्यादि अर्थवादवाक्यस्यापि विधि प्रामाण्य संरक्षणार्थं विधिना एकवाक्यत्वं स्वीकृत्यैव अर्थवर्णनं कर्तव्यं। तर्हि तेषां स्वार्थे प्रामाण्यं नास्ति, प्राशस्त्यपरत्वं वर्तते इति सर्वं स्वीकर्तुं शक्येत। वाक्यशेष प्रमाणान्तर संवादः अर्थक्रिया इदं सर्वम् एवं रूपेण परीक्षा कर्तव्या इति सूच्यते। वाक्यशेष प्रमाणान्तर संवाद अर्थक्रियादि परीक्षा परीक्षितस्य प्रत्यक्षस्य प्राबल्येन व्यवहारदशायामेव एतद्विरुद्धार्थग्राहिणः धूम एवाग्निर्दिवा ददृशे अदितिर्द्यौर्हु यजमानः प्रस्तरः इत्यादेः तद्विरोधेन अमुख्यार्थत्वे अपि तेषां तु अमुख्यार्थत्वं भवतु गौण्या वा लक्षणया वा तत्र प्रत्यक्ष अविरुद्धः अर्थः स्वीक्रियते इति उचितमेव। तेषाम् अमुख्यार्थत्वे अपि अद्वैतागमस्य परीक्षित प्रमाण विरोध अभावेन, अद्वैतागमस्य प्रत्यक्ष प्रमाण विरोधः अस्ति किन्तु तदानीं प्रत्यक्षं परीक्षितं नास्ति इति विशेषः। अद्वैतागमस्य परीक्षित प्रमाण विरोध अभावेन मुख्यार्थत्वोपपत्तेः प्रत्यक्षादेर्हि परीक्षया व्यावहारिक प्रामाण्यमात्रं सिद्धं तच्च अद्वैतागमेन न बाध्यते। व्यवहारदशायां घटः सन् इति प्रतीयते चेत् कोऽपि क्लेशो नास्ति, किन्तु घटः सन् इत्यत्र सत्वं मिथ्यात्वविरोधि सत्वं न। मिथ्यात्वं नाम त्रैकालिकनिषेधप्रतियोगित्वं। तर्हि मिथ्यात्वविरोधि सत्वं कीदृशं स्यात्? त्रैकालिकनिषेध अप्रतियोगित्वरूपं सत्वं स्यात्। किन्तु त्रैकालिकनिषेध अप्रतियोगित्वरूपं सत्वं वर्तमानमात्रग्राहिणा चक्षुषा कथं ग्रहीतुं शक्यते? नैव ग्रहीतुं शक्यते। अतः तादृशस्थले प्रत्यक्षस्य व्यावहारिकं प्रामाण्यमेव वर्तते, तच्च अद्वैतागमेन न बाध्यते। किं घटः सन् इति समीचीनं ज्ञानं नास्ति इति वा, घटे व्यावहारिकं सत्वमपि नास्ति इति आगमेन बोधितं वा, पारमार्थिकत्वं नास्ति इति खलु तावदेव बोधितं। तदेव अत्र वदन्ति प्रत्यक्षादेर्हि परीक्षया व्यावहारिक प्रामाण्यमात्रं सिद्धं तच्च न अद्वैतागमेन बाध्यते। बाध्यते तु तात्विकं प्रामाण्यं तत्तु परीक्षया न सिद्धमेव। तात्विकं प्रामाण्यं प्रत्यक्षस्य परीक्षया न सिद्धम्, अतो न विरोधः। तर्हि दृष्टान्त दार्ष्टान्तिकयोः वैषम्यमस्ति इति एतावदेव अत्र उक्तमस्ति। पश्यन्तु, धूम एवाग्नेः इत्यादेस्तु मुख्यार्थत्वे प्रत्यक्षादेर्व्यावहारिकं प्रामाण्यमपि व्याहन्येत। सः क्लेशः अस्ति। दिवाकाले धूमः एव दृश्यते, वह्निर्न दृश्यते इति वाक्यस्य मुख्यार्थः स्वीकृतः चेत् प्रत्यक्षेण यद् गृहीतं तस्य व्यावहारिकं प्रामाण्यमपि न स्यात् इति क्लेशो वर्तते। अतः तादृशस्थले प्रत्यक्ष अविरुद्धः अर्थः वक्तव्यः इति। किञ्च द्वितीयमेकं सिद्धिकारैः अत्र न निरूपितं, तथापि अवश्यं वक्तव्यं। यजमानः प्रस्तरः इत्यत्र प्रत्यक्षाविरोधाय गौणीवृत्तिः आश्रिता इति न्यायामृतकारैः आपादितम् अस्ति, किन्तु पूर्वमीमांसकानाम् अधिकरणं पश्यामः चेत् प्रत्यक्ष अविरोधाय लक्षणा आश्रिता इति नास्ति। प्रत्यक्ष अविरोधाय तत्र लक्षणाश्रयणं नास्ति। यतोहि प्रत्यक्ष अविरोधाय लक्षणाश्रयणम् इति यदि स्यात् तर्हि अवश्यं तत् कुत्रचित् अधिकरणे वक्तव्यं खलु। किमर्थं तत्र गौण्यावृत्त्या अर्थवर्णनं क्रियते इत्युक्ते अयमेकः अर्थवादः। प्रस्तरम् उत्तरं बर्हिषः प्रस्तरं साधयति इति किञ्चित् विधिवाक्यं, तस्य विधिवाक्यस्य यजमानः प्रस्तरः इति अर्थवादो वर्तते। अत्र प्रत्यक्षविरोधः वा अविरोधो वा किमपि न चिन्तितम् अधिकरणे। प्रत्यक्षविरोधः परिहर्तव्यः चेत्
प्रशंसापरत्वं स्वीकृत्यैव विरोधः परिहर्तव्यः इति नास्ति, नामधेयत्वं स्वीकृत्य विरोधः परिहर्तुं शक्यते इति बहवः उपायाः तत्र पूर्वपक्षिणा चिन्तिताः सन्ति। तत्र एकोऽपि अंशः एवं नास्ति। मीमांसकानां तु अयं विचारोऽपि नास्ति। यजमानः प्रस्तरः इत्यत्र प्रत्यक्ष अविरोधाय लक्षणा स्वीक्रियते इति शुद्धमीमांसकाः इदम् अवगन्तुमेव न शक्नुवन्ति इदं किम् उक्तमिति। यतोहि अधिकरणे तद् नास्ति एव तथा। अस्तु, इदं तु अस्मिन् सन्दर्भे सिद्धिकारैर्न उक्तं, किन्तु अन्यत्र सिद्धिकारैः इदम् उक्तमस्ति इति गुरुचरणैरुक्तं। कुत्र इति इदानीं न स्मर्यते मया, किन्तु यजमानः प्रस्तरः इत्यत्रापि प्रत्यक्ष विरोध परिहाराय लक्षणाश्रयणं नास्ति इत्येव मीमांसकानां सिद्धान्तः। अस्तु, पश्यन्तु प्रकृते किम् आगतं। धूम एवाग्नेः इत्यादेस्तु मुख्यार्थत्वे प्रत्यक्षादेर्व्यावहारिकं प्रामाण्यं व्याहन्येत, अतः विरोधात् तत्र अमुख्यार्थत्वम् इति विवेकः। एतादृशः विवेकः अपेक्षितः। कुत्र मुख्यार्थत्वं स्वीकर्तव्यं, कुत्र प्रत्यक्ष विरोधस्य परिगणनं कर्तव्यं। यत्र प्रत्यक्षस्य व्यावहारिकमपि प्रामाण्यं बाध्येत तादृशस्थले तद्रक्षणार्थं प्रत्यक्ष अविरुद्धः अर्थः स्वीकर्तव्यः। किन्तु अद्वैतागमेन यदा प्रत्यक्षस्य बाधः क्रियते तदानीं प्रत्यक्षस्य व्यावहारिकं प्रामाण्यमपि नास्ति इति तस्य न आशयः। देहात्मप्रत्ययो यद्वत् प्रमाणत्वेन कल्पितः तद्वदेव सर्वमपि आत्मनिश्चयपर्यन्तं प्रमाणमित्येव खलु अस्माकं सिद्धान्तो वर्तते इति जातम्। किञ्च अन्यत् अपि एकं न्यायामृतकारैः आपादितं तत्त्वमसि इति वाक्ये प्रत्यक्ष विरोध परिहाराय लक्षणाश्रयणमिति। इदमपि अनुचितं। सर्वान् ग्रन्थान् पश्यन्तु, तत्त्वमसि इत्यत्र प्रत्यक्ष विरोध परिहाराय लक्षणा इति कुत्रापि नास्ति। कुतः इत्युक्ते लक्षणा बीजं किम् इति सम्यक् ज्ञातव्यम्। अन्वयानुपपत्तिर्वा तात्पर्यानुपपत्तिर्वा लक्षणा बीजं, न तु प्रत्यक्ष विरोधो वा अविरोधो वा। काकेभ्यो दधिरक्ष्यताम् इति उच्यते। मात्रा पुत्रं प्रति इदं वाक्यमुक्तम्। अहं किञ्चित् बहिर्गत्वा आगच्छामि, अत्र अङ्गणे दधि स्थापितम् अस्ति, काकाः आगत्य उपघातं कुर्वन्ति, तन्मास्तु, काकेभ्यो दधिरक्ष्यताम् इति। पुत्रः तत्र क्रीडन् वर्तते, काकः आगच्छति निवारयति, मार्जारः आगच्छति चेत् किमपि न करोति इति स्याद्वा। इदानीं काकेभ्यो दधिरक्ष्यताम् इत्यत्र मुख्यार्थः समीचीनः, काकसकाशात् दध्नः रक्षणं कर्तव्यमिति। किन्तु तत्रापि लक्षणाम् आश्रित्य प्रत्यक्ष विरोधः कोऽपि नास्ति। काकेभ्यो दधिरक्षताम् इत्यत्र कः प्रत्यक्ष विरोधः, कोऽपि नास्ति। तथापि लक्षणाश्रिता खलु। एवमेव अन्यत् स्थलमस्ति। किं स्थलं, यष्टिः प्रवेशय इति। यष्टीनां तत्र प्रकोष्ठे प्रवेशः कर्तुं शक्यते, तत्र प्रत्यक्ष विरोधः कोऽपि नास्ति। किन्तु तात्पर्यम् अनुसृत्य तत्र लक्षणां स्वीकृत्य यष्टिधरान् प्रवेशय इति लक्षणया अर्थः वर्णितः। प्रत्यक्ष विरोधो वा अविरोधो वा नैव चिन्तितः। एवमेव गंगायां घोषः इत्यत्र प्रत्यक्ष विरोधाय लक्षणा नास्ति। प्रत्यक्ष विरोधाय लक्षणा इत्युक्ते घोषपदस्य मीने लक्षणा भवतु तर्हि। गंगायां मीनाः सन्ति इति अस्तु, तथा नास्ति। वक्तुः तात्पर्यम् अनुसृत्य। अतः एव सर्वेषु तार्किकग्रन्थेषु, मीमांसाग्रन्थेषु, वेदान्तप्रकरणग्रन्थेषु सर्वत्रापि तात्पर्यानुपपत्तिः लक्षणाबीजम्। तात्पर्यस्य उपपादनार्थं लक्षणा स्वीकर्तव्या न वा इति चिन्तनीयम्। प्रत्यक्ष विरोधो वा अविरोधो वा नैव अत्र चिन्तितः अस्ति ग्रन्थेषु। पश्यन्तु, यत्तु प्रत्यक्ष अविरोधाय तत्त्वं पदयोर्लक्षणा न आश्रीयेत इति यदापादनं तन्न कुतः षड्विधलिङ्गैः गतिसामान्येन च अखण्डे एव अवधार्यमाणस्य तात्पर्यस्य अनुपपत्तेः इत्युक्ते तात्पर्यानुपपत्तिः लक्षणाबीजम् इति अत्र सूचितम्। जीवेशगत सर्वज्ञत्व किञ्चिज्ञत्वादीनाम् ऐक्य अन्वये अनुपपत्तेश्च अन्वयानुपपत्तिरपि उक्ता। तात्पर्य विषयीभूत अखण्ड प्रतीति निर्वाहाय लक्षणाङ्गीकरणस्यैव उचितत्वात्। तात्पर्य विषयीभूत अन्वय निर्वाहाय लक्षणाश्रयणस्य सर्वत्र दर्शनात् कुत्रापि प्रत्यक्ष अविरोधाय लक्षणाश्रिता इति नास्ति। तात्पर्यानुपपत्ति परिहारार्थं लक्षणाश्रयणं सर्वत्र दृश्यते। तर्हि अस्माभिरपि तत्त्वमसि इति वाक्ये तात्पर्यानुपपत्ति परिहारार्थमेव लक्षणाश्रिता। अखण्डे तात्पर्यं, महावाक्यानाम् अखण्डे तात्पर्यम्। इदं कथम् अवगतम् इत्युक्ते लिङ्गैरवगतम्। षड्विध तात्पर्यग्राहक लिङ्गानि सन्ति। अनन्तरं गतिसामान्यं,
इदमपि एकं लिङ्गं गतिसामान्यमिति अभ्यासरूपे तात्पर्यलिङ्गे अन्तर्भवति गतिसामान्यादिति एकं सूत्रमस्ति तत्र भगवत्पादैः इदम् उक्तं महच्चैदं प्रामाण्यकारणं यत् वेदान्तानां चेतनकारणवादे समानगतित्वम् इति सर्वासु उपनिषत्सु चेतनकारणवादस्यैव समर्थनमस्ति इति तत्र अभ्यासो नाम एकस्यामेव उपनिषदि पुनः पुनः कथनम् अभ्यासः तस्यैव विषयस्य सर्वासु उपनिषत्सु पुनः पुनः कथनमिति गतिसामान्यम् इति किञ्चित् वैलक्षण्यं ब्रह्मविद्याभरणे उक्तमस्ति एकमधिकरणमस्ति पश्यन्तु चतुर्थे पादे प्रथमाध्यायस्य चतुर्थे पादे कारणत्वेन च आकाशादिषु यथा व्यपदिष्टोक्तेः इति यथा च एकस्याम् उपनिषदि ब्रह्म निरूपितं जगत्कारणत्वेन तथैव अन्यस्यामपि उपनिषदि निरूपितम् अतः गतिसामान्यम् अवगतिसामान्यम् अस्ति इदमपि अभ्यासरूपं तात्पर्यलिङ्गमेव तथा च किं जातं षड्विधलिङ्गैः गतिसामान्येन च अखण्डे तात्पर्यम् अवधृतं तर्हि अखण्डे अवधृतस्य तात्पर्यस्य उपपादनं कर्तव्यं चेत् तत्त्वमसि इत्यत्र लक्षणा स्वीकर्तव्या तत्र सप्रकारकबोधः न स्वीकर्तुं शक्यते अखण्डे खलु तात्पर्यं तर्हि निष्प्रकारकबोधः अवगन्तव्यः तर्हि विशेषणांशस्य परित्यागादिकं कर्तव्यम् इति तात्पर्यानुपपत्तिपरिहारार्थम् अखण्डे प्रतीयमानस्य तात्पर्यस्य संरक्षणार्थं तत्र लक्षणा आश्रिता न तु प्रत्यक्षविरोधपरिहाराय अग्रिम पदेषु किमुक्तमस्ति इत्युक्ते अन्वयानुपपत्तिरपि अस्ति जीवेशगत सर्वज्ञत्व किञ्चिज्ञत्वादीनाम् ऐक्यान्वये तत्त्वं पदार्थयोः ऐक्यं खलु बोधनीयमस्ति तर्हि विरुद्धधर्मवतोः कथम् ऐक्यम् उपपद्येत अतः ऐक्यान्वयः तत्र प्रतिपादनीयश्चेदपि विरुद्धधर्मयोः परित्यागः कर्तव्यः तर्हि अन्वयानुपपत्तिरपि अस्ति प्रत्यक्षविरोधो वा अविरोधो वा इति न तत्र चिन्तनीयम् जीवेशगत सर्वज्ञत्व किञ्चिज्ञत्वादीनाम् ऐक्यान्वये अनुपपत्तेश्च तात्पर्य विषयीभूत अखण्ड प्रतीति निर्वाहाय लक्षणाङ्गीकरणस्यैव उचितत्वात् यतो हि प्रत्यक्ष विरोधाभावेपि यष्टिः प्रवेशय ताकेभ्यो दधिरक्षताम् इत्यादौ लक्षणादर्शनात् तर्हि प्रत्यक्ष विरोधः लक्षणाबीजमिति नास्ति कुत्रापि तात्पर्यानुपपत्तिरेव लक्षणाबीजं तदेव अत्र वदन्ति तात्पर्य विषयीभूतान्वय निर्वाहाय एव लक्षणाश्रयणस्य सर्वत्र दर्शनात् इति जातं तर्हि तत्त्वमसि इति वाक्ये लक्षणाश्रिता तन्न निराकुर्मः लक्षणया एव तत्र अर्थवर्णनम् अस्ति किन्तु लक्षणा आश्रिता इति कुतः इत्युक्ते प्रत्यक्षविरोधपरिहारार्थम् इति अयम् अंशः समीचीनो नास्ति तात्पर्यविषयीभूतार्थप्रतीतिनिर्वाहाय लक्षणा आश्रिता वर्तते एतदुपरि समीचीनः एकः प्रश्नः अस्ति तत्त्वमस्यादिवाक्ये लक्षणाम् आश्रित्य अर्थवर्णनं क्रियते चेत् तस्य वाक्यस्य मुख्यार्थत्वं न स्यात् इदमेकं महावाक्यं भवतां मते इति अस्ति तर्हि महावाक्ये लक्षणाम् आश्रित्य अर्थवर्णनं क्रियते मुख्यार्थस्य त्यागः क्रियते अमुख्यार्थः स्वीक्रियते तर्हि अस्य यत् प्रधानं वेदान्तवाक्यं तस्य मुख्यार्थत्वमेव न स्यात् मुख्यार्थत्वं न स्यात् इति केन अभिप्रायेण उच्यते इत्युक्ते लक्षणया अर्थः उच्यते चेत् अमुख्यार्थत्वं शक्त्या वृत्त्या अर्थः उच्यते चेत् मुख्यार्थत्वम् इति न्यायामृतकाराणां भ्रान्तिः वर्तते एतादृश भ्रान्तिमूलकः अयं प्रश्नः लक्षणाम् आश्रित्य वाक्यार्थवर्णनं क्रियते चेत् वाक्यस्य अमुख्यार्थत्वं स्यात् अमुख्यः अर्थः यस्य वाक्यस्य तद्वाक्यम् अमुख्यार्थं तस्मिन् वाक्ये अमुख्यार्थत्वं कुतः लक्षणाम् आश्रित्य अर्थः वर्णितः इति कृत्वा तथा च इदानीम् अस्माभिरुक्तं तात्पर्यविषयीभूतार्थप्रतीतिनिर्वाहाय तत्त्वमसि इत्यादि वाक्येषु लक्षणा आश्रीयते इति इदं श्रुत्वा न्यायामृतकारैः प्रश्नः क्रियते तर्हि अस्य वाक्यस्य मुख्यार्थत्वं न स्यात् प्रश्नकर्तुः आशयः कः शक्त्या अर्थवर्णनं क्रियते चेत् वाक्यस्य मुख्यार्थत्वं लक्षणां स्वीकृत्य अर्थवर्णनं क्रियते चेत् वाक्यस्य अमुख्यार्थत्वं तर्हि भवता तत्त्वमसि इत्यत्र लक्षणा आश्रिता तर्हि वाक्यस्य अमुख्यार्थत्वं स्यात् इदं तु भवतां प्रधानं वाक्यं तत्र अमुख्यार्थत्वं स्वीकृतं भवता इति आशयेन प्रश्नः वर्तते न च
एवं सति अमुख्यार्थत्वं स्यात् इति वाच। एवं सति लक्षणामाश्रित्य अर्थवर्णनं क्रियते चेत् इति आशयः। एवं सति लक्षणाश्रयणं कृत्वा अर्थः वर्ण्यते चेत् तत्त्वमसि इत्यादि महावाक्यस्य अमुख्यार्थत्वं स्यात् इति न च वाच्यम्। भोः अमुख्यार्थत्वं स्यादिति केन अभिप्रायेण भवद्भिः आपाद्यते इति किञ्चित् विकल्पं पश्यामः। कुतः अमुख्यार्थत्वं? प्रतीयमानस्य त्यागः कृतः इति कृत्वा अमुख्यार्थत्वं वा, प्रतीयमानः अर्थः परित्यक्तः अर्थान्तरं किञ्चित् स्वीकृतम् इति कृत्वा अमुख्यार्थत्वं वा, अथवा शक्यार्थः न स्वीकृतः इति अशक्यार्थः कश्चित् स्वीकृतः इति कृत्वा अमुख्यार्थत्वं वा। भवद्भिः आपाद्यते तत्त्वमसि इत्यादि वाक्यानाम् अमुख्यार्थत्वं स्यादिति। अहं पृच्छामि अमुख्यार्थत्वे बीजं किम्? किमर्थम् अमुख्यार्थत्वं स्यादिति भवता आपाद्यते? प्रतीयमानस्य अर्थस्य परित्यागं कृत्वा अर्थान्तरं किञ्चित् स्वीकृतम् इति कृत्वा अमुख्यार्थत्वं स्यात् इति आपाद्यते वा, अथवा अशक्यार्थत्वं स्वीकृतम् इति कृत्वा अमुख्यार्थत्वं स्याद्वा इति विकल्पः कर्तव्यः। उभयथापि अस्माभिः न कृतम् अस्ति। प्रतीयमानस्य अर्थस्य परित्यागं कृत्वा अर्थान्तरं स्वीकृतम् इति वक्तुं न शक्यते। कुतः इति पश्यन्तु। तत्त्वमसि इति वाक्यं तत्पदं त्वंपदं च वर्तते, उभयोः समानविभक्त्यन्तत्वं वर्तते। तर्हि समानविभक्तिकत्वं वर्तते इति कृत्वा, इत्युक्ते पदयोः सामानाधिकरण्यं वर्तते इति कृत्वा अभेदः प्रतीयते एव। चैतन्य ऐक्यं प्रतीयते, पदयोः समानविभक्त्यन्तत्वं वर्तते चेत् अर्थयोरभेदः प्रतीयते। तर्हि स एव वाक्यार्थः इति मया यदा उच्यते तदानीं प्रतीयमानस्य अर्थस्य परित्यागं कृत्वा अर्थान्तवर्णनं क्व कृतं मया? अभेदः किं न प्रतीयते वा? समानविभक्तिकपदद्वयं वर्तते चेत् अभेदः प्रतीयते एव, शब्दमर्यादया एव प्रतीयते। तर्हि अभेदः प्रतीयमानः एव मया स्वीकृतः वर्तते। अतः प्रतीयमानस्य अर्थस्य परित्यागं कृत्वा अर्थान्तरं वर्णितम्, अतः अमुख्यार्थत्वं स्यात् इति न वक्तव्यम्। प्रतीयमान सामानाधिकरण्यं वर्तते इति कृत्वा ऐक्यं यत् प्रतीयते तदेव वाक्यार्थः इति मया उक्तम्। प्रतीयमानस्य अर्थस्य परित्यागः न कृतः। अस्तु, अशक्यार्थत्वं स्वीकृतं खलु इत्युक्ते, भोः अशक्यार्थत्वं स्वीकृतम् इत्यस्य कोऽर्थः? तत्पदस्य कः अर्थः? सर्वज्ञत्वविशिष्टं चैतन्यम् इत्यर्थः। तत्र सर्वज्ञत्वांशः मया त्यक्तः। यः अंशः स्वीकृतः सः शक्यार्थः एव। तत्पदस्य सर्वज्ञत्वविशिष्टं चैतन्यम् इत्यर्थः, त्वंपदस्य अल्पज्ञत्वविशिष्टं चैतन्यम् इत्यर्थः। विशेष शक्यार्थः महान् वर्तते, तत्र एकः अंशः मया त्यक्तः। यः अंशः स्वीकृतः सः शक्यार्थो न वा, सोऽपि शक्यार्थः एव खलु। सर्वज्ञत्वविशिष्टं चैतन्यम् इति तत्पदस्य शक्यार्थः। तत्र शक्यार्थस्य एकदेशः मया त्यक्तः, अपरः देशः यः स्वीकृतः सः शक्यार्थः एव खलु। तर्हि अशक्यार्थत्वं जातम् इति कृत्वा अमुख्यार्थत्वं स्यादित्यपि आपादयितुं न शक्यते इति सिद्धिकाराणाम् आशयः वर्तते। तत्र भागत्यागलक्षणा वर्तते, जहदजहल्लक्षणा वर्तते। भोः, जहदजहल्लक्षणा इति किञ्चित् नाम कृतं, सम्यक्। भागत्यागलक्षणा इति किञ्चित् नाम अस्ति, किन्तु तत्र अलक्ष्य शक्यभिन्नः कोऽपि अर्थः न स्वीकृतः एव। शक्यांशस्य एकस्य त्यागः कृतः, अपरः यः अंशः स्वीक्रियते सः शक्यार्थः एव इति स्थितिः वर्तते इति सिद्धिकाराः वदन्ति। न च एवं सति अमुख्यार्थत्वं स्यादिति वाच्यम्। एवं सति अमुख्यार्थत्वं स्यात् इति न च वाच्यम्। कुतः? तद्धि अमुख्यार्थत्वं हि प्रतीयमानार्थ परित्यागेन अर्थान्तरपरत्वं वा अशक्यार्थत्वं वा इति विकल्पद्वयं कर्तव्यं। किं प्रतीयमानस्य अर्थस्य परित्यागः कृतः इति कृत्वा अमुख्यार्थत्वम् आपाद्यते वा, अथवा अशक्यार्थत्वं स्वीकृतम् इति कृत्वा अमुख्यार्थत्वम् आपाद्यते वा? न आद्यः। सामानाधिकरण्येन प्रतीयमानस्य ऐक्यस्य अत्यागात्। भो, प्रतीयमानः अर्थः सामानाधिकरण्यं वर्तते। तत्त्वमसि इत्यत्र जीववाचकमेकं पदम्, ईश्वरवाचकम् अपरं पदम्, पदद्वयमपि समानविभक्तिकं वर्तते, तेन उभयोरभेदः प्रतीयते। तर्हि प्रतीयमानस्य अर्थस्य त्यागः एव न कृतः मया, प्रतीयमानम् ऐक्यं स्वीकृतम्। नाद्यः सामानाधिकरण्येन प्रतीयमानस्य ऐक्यस्य अत्यागात्। अस्तु, अशक्यार्थत्वं स्वीकृतम् इति कृत्वा अमुख्यार्थत्वम् इति द्वितीयः पक्षः अभ्युपगम्यते वा? तदपि न। नान्त्यः जहदजहल्लक्षणाश्रयेण
शक्यैकदेशपरित्यागे अपि सोऽयं देवदत्तः इत्यादि वाक्ये इव शक्यैकदेशस्य अन्वय अभ्युपगमात् सोऽयं देवदत्तः इत्यत्रापि भागत्यागलक्षणा वर्तते, जहदजः लक्षणा वर्तते, किन्तु कः अंशः त्यज्यते? तद्देशः इति विशेषणं त्यज्यते, एतद्देशः एतत् कालः इति विशेषणं त्यज्यते। देवदत्तः इति तु शब्दस्यैव अर्थः खलु। तर्हि तद्वत् प्रकृतेऽपि कृतं। नान्त्यः जहदजहल्लक्षणाश्रयणेन शक्यैकदेशपरित्यागे अपि सोऽयं देवदत्तः इति वाक्ये इव शक्यैकदेशस्य अन्वय अभ्युपगमात्। अत्र लक्षणापदं किमर्थं तर्हि? विशेषणबाधेन विशेषमात्र अन्वयस्यैव अत्र लक्षणाशब्देन व्यपदेशादिति। लक्षणाशब्देन इदमेव व्यपदिश्यते इति। विशेषणांश परित्याग पुरस्सरं विशेष्यांशस्य स्वीकारः, इदमेव तत्र लक्षणापदेन स्वीकर्तव्यम्। अत्र प्राचीनानाम् आचार्याणां सम्मतिः प्रदर्श्यते। तथा च उक्तं वाचस्पतिमिश्रैः प्रस्तरादिवाक्यम् अन्यशेषत्वात् अमुख्यार्थम्, अद्वैतवाक्यं तु अनन्यशेषत्वात् मुख्यार्थमेव। एतदुपरि महान् पूर्वपक्षः अग्रे भविष्यति, किन्तु अस्य वचनस्य अर्थं वदामि। शक्त्या वा लक्षणया वा वाक्यस्य अर्थः उच्यते इत्येतावता मुख्यार्थत्वं वा अमुख्यार्थत्वं वा इति न वक्तव्यम्। शक्त्या वा लक्षणया वा येन केनचित् प्रकारेण यः वाक्यार्थः सिद्ध्यति सः वाक्यार्थः अन्यस्य अङ्गं चेत् तद्वाक्यम् अमुख्यार्थम्। शक्त्या वा लक्षणया वा कश्चिदर्थः प्रतीयते, सः अर्थः अनन्यशेषः चेत् तद्वाक्यं मुख्यार्थमेव। अद्वैतवाक्यस्य लक्षणया चैतन्यमित्यर्थः उच्यते, किन्तु तच्चैतन्यम् अन्यत्र विनियुज्यते वा? चैतन्यस्य अन्याङ्गत्वं वर्तते वा? नैव वर्तते। तर्हि तादृशस्थले मुख्यार्थत्वमेव। यजमानः प्रस्तरः इत्यत्र तु अमुख्यार्थं, यतोहि वाक्यार्थः कः? गौण्यावृत्त्या तत्र प्रशंसापरत्वं स्वीक्रियते। तर्हि प्रशंसायाः तत्र विधिना एकवाक्यत्वं वर्तते, अन्यशेषत्वं वर्तते इति कृत्वा यत्र प्रतीयमानस्य अर्थस्य अन्यशेषत्वं तत्रैव वाक्यस्य अमुख्यार्थत्वं, यत्र प्रतीयमानस्य वाक्यार्थस्य अनन्यशेषत्वम्, अन्यशेषत्वं नास्ति तत्र मुख्यार्थमेव। तत्र किं ज्ञातव्यमस्ति? शक्त्या अर्थः लब्धो वा लक्षणया अर्थो लब्धो वा इति न चिन्तनीयमस्ति। कथं वा लभ्यतां सः अर्थः? सः अन्यशेषत्वेन प्रतीयते वा? तर्हि अमुख्यार्थम्। अन्यशेषत्वं नास्ति वा? तर्हि मुख्यार्थमेव। प्रतीयमानस्य अर्थस्य अन्यशेषत्वे अमुख्यार्थत्वम्, अन्यशेषत्व अभावे मुख्यार्थत्वम् इति। इदानीं यजमानः प्रस्तरः इत्यत्रापि लक्षणा आश्रिता, तत्त्वमसि इत्यत्रापि लक्षणा आश्रिता। यजमानः प्रस्तरः इत्यत्र प्रशंसा इति वाक्यस्य अर्थः, विधेयस्य प्रशंसा अनेन वाक्येन क्रियते। प्रशंसायाः स्वार्थे तात्पर्यं नास्ति। किमर्थं प्रशंसा इति? विधेयस्य अन्यत्र विधिना एकवाक्यत्वम्, अन्यत्र विनियोगः कर्तव्यः खलु। लक्षणया वा शक्त्या वा यः अर्थः अवगतः सः अन्यत्र विनियुज्यते चेत् तद्वाक्यम् अमुख्यार्थमेव। तत्त्वमसि इत्यत्रापि लक्षणा स्वीकृता, किन्तु प्रतीयमानस्य चैतन्याभेदस्य कुत्रापि अन्यत्र विनियोगो नास्ति खलु, अन्यशेषत्वं नास्ति। तर्हि तद्वाक्यं मुख्यार्थमेव इति वाचस्पतिमिश्रैरपि उक्तं। पूर्वमीमांसकानामपि स एव अभिप्रायः उक्तं हि शाबरभाष्ये न विधौ परशब्दार्थः इति एतावत्पर्यन्तम् एकः अस्य प्रकरणस्य महान् भागः कृतः। इतः परं वाचस्पतिमिश्राणाम् एकं यद् वाक्यमस्ति तदुपरि पुनः प्रकारान्तरेण पूर्वपक्षः क्रियते। यदि अवकाशो लभ्यते तर्हि कालान्तरे अस्य प्रकरणस्य समाप्तिं कुर्मः। अद्य तु अत्रैव समापनीयं वर्तते। एतावत्पर्यन्तं मासं यावत् प्रायः 20 पाठाः अस्माकं जाताः स्युः। तत्र ये मम कृते एतद्बोधने अवकाशं कल्पितवन्तः तेभ्यः सर्वेभ्यः अधिकारिभ्यः कार्तज्ञं निवेदयामि। विशेषेण तत्र संस्कृतविभागाध्यक्षाः स्वामिपादाः जपसिद्धानन्दमहाराजाः, तेषां कृते अपि विशेषेण कार्तज्ञं विनिवेद्य विरमामि। यदि केऽपि प्रश्नाः सन्ति तर्हि अवश्यं पृच्छन्तु, अन्यथा मङ्गलं कृत्वा उपसंहरामः।
प्रश्नः नास्ति महोदय। अस्तु अस्तु, तर्हि समापयामः। पुनरपि आम् कालान्तरे अवकाशो लभ्यते चेत् पुनर्मिलामः। अस्तु आचार्य, नमो एवं नमः। मायाकल्पितमातृकामुखमृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।